श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं द्विषष्टितमः सर्गः वानरैर्मधुवनरक्षकाणां दधिमुखस्य च पराभवः सभृत्यस्य दधिमुखस्य सुग्रीवपार्श्वे गमनञ्च तानुवाच हरिश्रेष्ठो हनूमान् वा अभ्यग्रमनसो यूयं मधुसेवत वा अहमावर्जयिष्यामि युष्माकं परिपन्थिनः श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किमङ्गं पुनरीदृशम् अङ्गदस्य मुखाच्छ्रुत्वा वचनं वानरर्षभाः साधुसाध्वितिसङ्घृष्टा वानराः प्रत्यपूजयन् पूजयित्वाङ्गदं सर्वे वानरा, वानरा। वानरर्षभम् जग्मर्मधुवनं यत्र नदी वेग इव द्रुमं ते मधुवनं पालानाक्रम्यशक्तितः अतिसर्गाच्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपो सर्वे मधुतदा रसवत्फलमादधुः उत्पत्ति च तथा सर्वे वनपालान् समागतान् ते ताडयन्ता सतसा सक्ता मधुवने तदा मधुनिद्रोणमात्राणि बाहुभिः परिगृह्यते पिबन्ति कपयः केचित् सङ्घसस्तत्र हृष्टवत् घ्नन्ति स्म सहिता सर्वे भक्षयन्ति तथा परे केचित्पीत्वापविध्यन्ति मधूनि मधुपिङ्गला मधुक्षिष्टेन केचिच्च जघ्नुरन्योन्यमुत्कटा अपरे वृक्षमूलेषु शाखाग्रह्यव्यवस्थिता अत्यर्थं च मदग्लानापर्णान्यास्तीर्यसे रते वेगा प्लवगा मधुमत्ताश्च हृष्टवत् क्षिपन्त्यपि तथा न्यूनं स्खलन्ति च तथापरे केचिच्छेदान् प्रकुर्वन्ति कूजन्ति हरयो मधुना मत्ता केचित् सुप्तामहितले दृष्टा केचिद् हसन्त्यन्ये केचित् कुर्वन्ति चेतरत् कृत्वा केचिद्वदन्त्यन्ये केचिद्बुध्यन्ति चेतरत् येप्यत्र मधुपाला स्युः प्रेष्यादधिमुखस्य तु तेऽपि तैर्वानरैभिर् तेऽपितैर्वानरैर्भीमयि प्रतिषिद्धा दिशो गता जानुभिश्च प्रघृष्टाश्च देवमार्गञ्च दर्शिता अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः हनुमता दत्तवरैर्हतं मधुवनं बलात् वयं च जानुभिर्घृष्टा दर्शिता तदा दधिमुखा क्रुद्धो वनय वनपस्तत्र वा हतं मधुवनं श्रुत्वा सान्त्वया मास तान् हरीन् एता गच्छत गच्छामो वानरा वानरानतिदर्पितान् बलेनावारयिष्यामि प्रभुञ्जानान् मधुत्तमं श्रुत्वा दधिमुखश्चेदं वचनं वानरर्सभा पुनर्वीरामधुवनं तेनैव सहिता ययुः मध्ये चैषां दधिमुखा सुप्रगृह्य महातरुं समभ्यधावन् वेगेन सर्वे ते च प्लवङ्गमा ते शिलापादपांश्चैव पाषाणानपि वा नरा गृहीत्वाभ्यागमन् क्रुद्धा यत्र ते कपिकुञ्जरा बलान् निवारयन्तश्च आसे दुर्हरयो हरीन् सन्दष्टौष्ठपुटा क्रुद्धा भर्त्सयन्तो मुहुर्मुहुः अथ दधिमुखं क्रुद्धं वा नरपुङ्गवा अभ्यधावन्तवेगेन हनुमत्प्रमुखास्तदा सवृक्षं तं महाबाहुमापतन्तं महाबलम् वेगवन्तं विजग्राहबाहुभ्यां कुपितो गदा मदान्धो न कृपां चक्रे आर्यको ममेति सः अथैनं निष्पिपेशासो वेगेन वसुधातले स भग्नबाहुरुमुखो विह्वला शोडितोक्षितः प्रमुमोहमहावीरो मुहूर्तं कपिकुञ्जरः स कथञ्चिद्विमुक्तस्तैर्वानरैर्वानरर्षभः उवाचैकान्तमागत्य स्वान्भृत्यान् समुपागतान् एता गक्षत गच्छामो भर्ता नो यत्र वानरः सुग्रीवो विपुलग्रीवा सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं श्रावयिष्याम पार्थिवे वचनं श्रुत्वा घातयिष्यति वा नरान् इष्टं मधुवनं ह्येतत् सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदं स वानर स वानरानिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवा ससुहृज्जनान् बद्ध्यायेते दुरात्मानो नृपाग्या परिपन्थिनः अमरसप्रभवो रुषा सफलो मे भविष्यति एवमुक्त्वा दधिमुखो वनपालान् महाबलः जगामसहस्रोत्पत्यवनपालयसमन्वितः निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सुतो धीमान् सुग्रीवो यत्र वानरः रामञ्च लक्ष्मणञ्चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगति माकासां निपपातहा सनिपत्त्य महाबीरा सर्वाइश्ते परिवारिता हरिर्दधिमुखापालय पाला नाम परमेश्वरहा सदीना बदनों भोत्वा कृत्वा सेरसीचां जलिम सुग्रीवश्चा सुताओ मूर्धना चरणों प्रत्यपी दयत इत्यार से श्रीमद् रामायणे वाल्मीकिये आदि का बेसुंदर कांडे दुष्स्वप्न तमाश सरगह। जय श्री राम।